ॐ श्रीमात्रे नमः। ॐ श्रीमहाराज्ञै नमः। ॐ श्रीमल्सिंहासनेश्वर्यै नमः। ॐ चिदग्निकुण्डसम्भूतायै नमः। ॐ देवकार्यसमुद्यतायै नमः। ॐ उद्यद्भानुसहस्राभायै नमः। ॐ चतुर्बाहुसमन्वितायै नमः। ॐ रागस्वरूपपाषाढ्यायै नमः। ॐ क्रोधाकाराङ्कुशोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदण्डायै नमः। ॐ पञ्चतन्मात्रसायकायै नमः। ॐ निजारुणप्रभापूरमज्जल्ब्रह्माण्डमण्डलायै नमः। ॐ चम्बकाशोकपुन्नागसौगन्धिकलसल्कजायै नमः। ॐ कुरुविन्दमणिश्रेणीकनल्कोडीरमण्डितायै नमः। ॐ अष्टमीचन्द्रविभ्राजदलिगस्थलशोभितायै नमः। ॐ मुखचन्द्रकलङ्गाभमृगनाभिविशेषकायै नमः। ॐ वदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः। ॐ वक्त्रलक्ष्मीपरीवाहचलन्मीनाभलोचनायै नमः। ॐ नवचम्बकपुष्पाभनासादण्डविराजितायै नमः। ॐ ताराकान्तितिरस्कारि नासाभरणभासुरायै नमः। ॐ कदम्बमञ्जरीक्लुप्तकर्णपूरमनोहरायै नमः। ॐ ताडङ्गयुगलीभूततपनोडुपमण्डलायै नमः। ॐ पद्मरागशिलादर्शपरिभाविकपोलभुवे नमः। ॐ नवविद्रुमबिम्बश्रेण्यकारिरदनच्छदायै नमः। ॐ शुद्धविद्यागुराङ्कारद्विजपङ्क्तिद्वयोज्ज्वलायै नमः। ॐ कर्पूरवीडिकामोदसमाकर्षद्दिगन्तरायै नमः। ॐ निजसल्लापमाधुर्यविनिर्भत्सितकच्छप्यै नमः। ॐ मन्दस्मितप्रभापूरमज्जल्कामेशमानसायै नमः। ॐ अनाकलितसादृश्यचिबुकश्रीविराजितायै नमः। ॐ कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरायै नमः। ॐ कनकाङ्गदकेयूरकमनीयभुजान्वितायै नमः। ॐ रत्नग्रैवेयचिन्दाकलोलमुक्ताफलान्वितायै नमः। ॐ कामेश्वरप्रेमरत्नमणिप्रतिपणस्तन्यै नमः। ॐ नाभ्यालवालरोमाळिलताफलकुजद्वयै नमः। ॐ लक्ष्यरोमलताधारता समुन्नेयमध्यमायै नमः। ॐ स्तनभारधळन्मध्यपट्टबन्धवलित्रयायै नमः। ॐ अरुणारुणकौसुम्भवस्त्रभास्वल्कडितट्यै नमः। ॐ रत्नकिङ्गिणिकारम्यरशनादामभूषितायै नमः। ॐ कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्वितायै नमः। ॐ माणिक्यमकुटाकारजानुद्वयविराजितायै नमः। ॐ इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्खिकायै नमः। ॐ गूढगुल्फायै नमः। ॐ कूर्मपृष्ठजयिष्णुप्रबदान्वितायै नमः। ॐ नखदीधितिसंच्छन्ननमज्जनतमोगुणायै नमः। ॐ पदद्वयप्रभाजालपराकृतसरोरुहायै नमः। ॐ शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजायै नमः। ॐ मराळीमन्दगमनायै नमः। ॐ महालावण्यशेवधये नमः। ॐ सर्वारुणायै नमः। ॐ मनवद्याङ्गै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ शिवकामेश्वरङ्गस्थायै नमः। ॐ शिवायै नमः। ॐ स्वाधीनवल्लभायै नमः। ॐ सुमेरुमध्यशृङ्गस्थायै नमः। ॐ श्रीमन्नगरनायिकायै नमः। ॐ चिन्तामणिगृहान्तस्थायै नमः। ॐ पञ्चब्रह्मासनस्थितायै नमः। ॐ महापद्माडवीसंस्थायै नमः। ॐ कदम्बवनवासिन्यै नमः। ॐ सुधासागरमध्यस्थायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायिन्यै नमः। ॐ देवर्षिगणसङ्घातस्तूयमानात्मवैभवायै नमः। ॐ भण्डासुरवधोद्युक्तशक्तिसेनासमन्वितायै नमः। ॐ सम्बल्करी समारूढसिन्धुरव्रजसेवितायै नमः। ॐ अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृतायै नमः। ॐ चक्रराजरथारूढ सर्वायुधपरिष्कृतायै नमः। ॐ गेयचक्ररथारूढमन्त्रिणी परिसेवितायै नमः। ॐ किरिचक्ररथारूढदण्डनाथापुरस्कृतायै नमः। ॐ ज्वालामालिनिकाक्षिप्तवह्निप्राकारमध्यगायै नमः। ॐ भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षितायै नमः। ॐ नित्यापराक्रमाटोपनिरीक्षणसमुत्सुकायै नमः। ॐ भण्डपुत्रवधोद्युक्तबालाविक्रमनन्दितायै नमः। ॐ मन्द्रिण्यम्बा विरचितविशङ्गवधतोषितायै नमः। ॐ विशुक्रप्राणहरणवाराहि वीर्यनन्दितायै नमः। ॐ कामेश्वरमुखालोककल्पितश्रीगणेश्वरायै नमः। ॐ महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षितायै नमः। ॐ भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिण्यै नमः। ॐ कराङ्गुलिनखोल्पन्ननारायणदशाकृत्यै नमः। ॐ महापाशुपदास्त्राग्निनिर्दग्धासुरसैनिकायै नमः। ॐ कामेश्वरास्त्रनिर्दग्धसभण्डासुरशून्यकायै नमः। ॐ ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवायै नमः। ॐ हरनेत्राग्निसंदग्धकामसञ्जीवनौषध्यै नमः। ॐ श्रीमद्वाग्भवकूडैकस्वरूपमुखपङ्कजायै नमः। ॐ कण्ठाधकडिपर्यन्तमध्यकूडस्वरूपिण्यै नमः। ॐ शक्तिकूडैकतापन्नकट्यथो भागधारिण्यै नमः। ॐ मूलमन्त्रात्मिकायै नमः। ॐ मूलकूडत्रयकळेवरायै नमः। ॐ कुलामृतैकरसिकायै नमः। ॐ कुलसङ्गेतपालिन्यै नमः। ॐ कुलाङ्गनायै नमः। ॐ कुलान्दस्थायै नमः। ॐ कौलिन्यै नमः। ॐ कुलयोगिन्यै नमः। ॐ अकुलायै नमः। ॐ समयान्दस्थायै नमः। ॐ समयाचारतल्परायै नमः। ॐ मूलाधारैकनिलयायै नमः। ॐ ब्रह्मग्रन्थिविभेदिन्यै नमः। ॐ मणिपूरान्तरुदितायै नमः। ॐ विष्णुग्रन्थिविभेदिन्यै नमः। ॐ आज्ञाचक्रान्तराळस्थायै नमः। ॐ रुद्रग्रन्थिविभेदिन्यै नमः। ॐ सहस्राराम्बुजारूढायै नमः। ॐ सुधासाराभिवर्षिण्यै नमः। ॐ तडिल्लता समरुच्यै नमः। ॐ षट्चक्रोपरिसंस्थितायै नमः। ॐ महासक्त्यै नमः। ॐ कुण्डलिन्यै नमः। ॐ विसतन्दुतनीयस्यै नमः। ॐ भवान्यै नमः। ॐ भावनागम्यायै नमः। ॐ भवारण्यकुठारिकायै नमः। ॐ भद्रप्रियायै नमः। ॐ भद्रमूर्त्यै नमः। ॐ भक्तसौभाग्यदायिन्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ भक्तिगम्यायै नमः। ॐ भक्तिवश्यायै नमः। ॐ भयापहायै नमः। ॐ शाम्भव्यै नमः। ॐ शारदाराध्यायै नमः। ॐ शर्वाण्यै नमः। ॐ शर्मदायिन्यै नमः। ॐ शाङ्कर्यै नमः। ॐ श्रीकर्यै नमः। ॐ साध्वै नमः। ॐ शरच्चन्द्रनिभाननायै नमः। ॐ शातोदर्यै नमः। ॐ शान्तिमत्यै नमः। ॐ निराधारायै नमः। ॐ निरञ्जनायै नमः। ॐ निर्लेपायै नमः। ॐ निर्मलायै नमः। ॐ नित्यायै नमः। ॐ निराकारायै नमः। ॐ निराकुलायै नमः। ॐ निर्गुणायै नमः। ॐ निष्कलायै नमः। ॐ शान्तायै नमः। ॐ निष्कामायै नमः। ॐ निरुपप्लवायै नमः। ॐ नित्यमुक्तायै नमः। ॐ निर्विकारायै नमः। ॐ निष्प्रपञ्चायै नमः। ॐ निराश्रयायै नमः। ॐ नित्यशुद्धायै नमः। ॐ नित्यबुद्धायै नमः। ॐ निरवद्यायै नमः। ॐ निरन्तरायै नमः। ॐ निष्कारणायै नमः। ॐ निष्कळङ्कायै नमः। ॐ निरुपाधये नमः। ॐ निरीश्वरायै नमः। ॐ नीरागायै नमः। ॐ रागमथनायै नमः। ॐ निर्मदायै नमः। ॐ मदनाशिन्यै नमः। ॐ निश्चिन्तायै नमः। ॐ निरहङ्गारायै नमः। ॐ निर्मोहायै नमः। ॐ मोहनाशिन्यै नमः। ॐ निर्ममायै नमः। ॐ ममताहन्त्रै नमः। ॐ निष्पापायै नमः। ॐ पापनाशिन्यै नमः। ॐ निष्क्रोधायै नमः। ॐ क्रोधशमन्यै नमः। ॐ निर्लोभायै नमः। ॐ लोभनाशिन्यै नमः। ॐ निस्संशयायै नमः। ॐ संशयघ्न्यै नमः। ॐ निर्भवायै नमः। ॐ भवनाशिन्यै नमः। ॐ निर्विकल्पायै नमः। ॐ निराबाधायै नमः। ॐ निर्भेदायै नमः। ॐ भेदनाशिन्यै नमः। ॐ निर्नाशायै नमः। ॐ मृत्युमधन्यै नमः। ॐ निष्क्रियायै नमः। ॐ निष्परिग्रहायै नमः। ॐ निस्तुलायै नमः। ॐ नीलचिकुरायै नमः। ॐ निरपायायै नमः। ॐ निरत्ययायै नमः। ॐ दुर्लभायै नमः। ॐ दुर्गमायै नमः। ॐ दुर्गायै नमः। ॐ दुःखहन्त्र्यै नमः। ॐ सुखप्रदायै नमः। ॐ दुष्टदूरायै नमः। ॐ दुराचारशमन्यै नमः। ॐ दोषवर्जितायै नमः। ॐ सर्वज्ञायै नमः। ॐ सान्द्रकरुणायै नमः। ॐ समानाधिकवर्जितायै नमः। ॐ सर्वशक्तिमय्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ सल्गतिप्रदायै नमः। ॐ सर्वेश्वर्यै नमः। ॐ सर्वमय्यै नमः। ॐ सर्वमन्त्रस्वरूपिण्यै नमः। ॐ सर्वयन्त्रात्मिकायै नमः। ॐ सर्वतन्त्ररूपायै नमः। ॐ मनोन्मन्यै नमः। ॐ महेश्वर्यै नमः। ॐ महादेव्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ मृढप्रियायै नमः। ॐ महारूपायै नमः। ॐ महापूज्यायै नमः। ॐ महापातकनाशिन्यै नमः। ॐ महामायायै नमः। ॐ महासत्त्वायै नमः। ॐ महाशक्त्यै नमः। ॐ महारत्यै नमः। ॐ महाभोगायै नमः। ॐ महैश्वर्यायै नमः। ॐ महावीर्यायै नमः। ॐ महाबलायै नमः। ॐ महाबुद्ध्यै नमः। ॐ महासिद्ध्यै नमः। ॐ महायोगेश्वरेश्वर्यै नमः। ॐ महातन्त्रायै नमः। ॐ महामन्त्रायै नमः। ॐ महायन्त्रायै नमः। ॐ महासनायै नमः। ॐ महायागक्रमाराध्यायै नमः। ॐ महाभैरवपूजितायै नमः। ॐ महेश्वर महाकल्पमहाताण्डवसाक्षिण्यै नमः। ॐ महाकामेश महिष्यै नमः। ॐ महात्रिपुरसुन्दर्यै नमः। ॐ चतुष्षष्ट्युपचाराढ्यायै नमः। ॐ चतुष्षष्टिकलामय्यै नमः। ॐ महाचतुष्षष्टिकोटियोगिनीगणसेवितायै नमः। ॐ मनुविद्यायै नमः। ॐ चन्द्रविद्यायै नमः। ॐ चन्द्रमण्डलमध्यगायै नमः। ॐ चारुरूपायै नमः। ॐ चारुहासायै नमः। ॐ चारुचन्द्रकलाधरायै नमः। ॐ चराचरजगन्नाथायै नमः। ॐ चक्रराजनिकेतनायै नमः। ॐ पार्वत्यै नमः। ॐ पद्मनयनायै नमः। ॐ पद्मरागसमप्रभायै नमः। ॐ पञ्चप्रेतासनासीनायै नमः। ॐ पञ्चब्रह्मस्वरूपिण्यै नमः। ॐ चिन्मयै नमः। ॐ परमानन्दायै नमः। ॐ विज्ञानघनरूपिण्यै नमः। ॐ ध्यानध्यातृध्येयरूपायै नमः। ॐ धर्माधर्मविवर्जितायै नमः। ॐ विश्वरूपायै नमः। ॐ जागरिण्यै नमः। ॐ स्वपन्त्यै नमः। ॐ तैजसात्मिकायै नमः। ॐ सुप्तायै नमः। ॐ प्राज्ञात्मिकायै नमः। ॐ तुर्यायै नमः। ॐ सर्वावस्थाविवर्जितायै नमः। ॐ सृष्टिकर्त्रै नमः। ॐ ब्रह्मरूपायै नमः। ॐ गोप्त्रै नमः। ॐ गोविन्दरूपिण्यै नमः। ॐ संहारिण्यै नमः। ॐ रुद्ररूपायै नमः। ॐ तिरोधानकर्यै नमः। ॐ ईश्वर्यै नमः। ॐ सदाशिवायै नमः। ॐ अनुग्रहदायै नमः। ॐ पञ्चकृत्यपरायणायै नमः। ॐ भानुमण्डलमध्यस्थायै नमः। ॐ भैरव्यै नमः। ॐ भगमालिन्यै नमः। ॐ पद्मासनायै नमः। ॐ भगवत्यै नमः। ॐ पद्मनाभसहोदर्यै नमः। ॐ उन्मेषनिमिषोत्पन्नविपन्नभुवनावल्यै नमः। ॐ सहस्रशीर्षवदनायै नमः। ॐ सहस्राक्ष्यै नमः। ॐ सहस्रपदे नमः। ॐ मा ब्रह्मकीडजनन्यै नमः। ॐ वर्णाश्रमविधायिन्यै नमः। ॐ निजाज्ञारूपनिगमायै नमः। ॐ पुण्यापुण्यफलप्रदायै नमः। ॐ श्रुतिसीमन्दसिन्दूरीकृतपादाब्जधूलिकायै नमः। ॐ सकलागमसन्दोहशुक्तिसम्पुटमौक्तिकायै नमः। ॐ पुरुषार्थप्रदायै नमः। ॐ पूर्णायै नमः। ॐ भोगिन्यै नमः। ॐ भुवनेश्वर्यै नमः। ॐ अम्बिकायै नमः। ॐ अनादिनिधनायै नमः। ॐ हरिब्रह्मेन्द्रसेवितायै नमः। ॐ नारायण्यै नमः। ॐ नादरूपायै नमः। ॐ नामरूपविवर्जितायै नमः। ॐ ह्रीङ्गार्यै नमः। ॐ ह्रीमत्यै नमः। ॐ हृद्यायै नमः। ॐ हेयोपादेयवर्जितायै नमः। ॐ राजराजार्चितायै नमः। ॐ राज्ञै नमः। ॐ रम्यायै नमः। ॐ राजीवलोचनायै नमः। ॐ रञ्जिन्यै नमः। ॐ रमण्यै नमः। ॐ रस्यायै नमः। ॐ रणकिङ्गिणिमेखलायै नमः। ॐ रमायै नमः। ॐ रागेन्दुवदनायै नमः। ॐ रतिरूपायै नमः। ॐ रतिप्रियायै नमः। ॐ रक्षाकर्यै नमः। ॐ राक्षसघ्न्यै नमः। ॐ रामायै नमः। ॐ रमणलम्पडायै नमः। ॐ काम्यायै नमः। ॐ कामकलारूपायै नमः। ॐ कदम्बकुसुमप्रियायै नमः। ॐ कल्याण्यै नमः। ॐ जगतीकन्दायै नमः। ॐ करुणारससागरायै नमः। ॐ कलावत्यै नमः। ॐ कलालापायै नमः। ॐ कान्तायै नमः। ॐ कादम्बरीप्रियायै नमः। ॐ वरदायै नमः। ॐ वामनयनायै नमः। ॐ वारुणीमदविह्वलायै नमः। ॐ विश्वाधिकायै नमः। ॐ वेदवेद्यायै नमः। ॐ विन्ध्याचलनिवासिन्यै नमः। ॐ विधात्रै नमः। ॐ वेदजनन्यै नमः। ॐ विष्णुमायायै नमः। ॐ विलासिन्यै नमः। ॐ क्षेत्रस्वरूपायै नमः। ॐ क्षेत्रेश्यै नमः। ॐ क्षेत्रक्षेत्रज्ञपालिन्यै नमः। ॐ क्षयवृद्धिविनिर्मुक्तायै नमः। ॐ क्षेत्रपालसमर्चितायै नमः। ॐ विजयायै नमः। ॐ विमलायै नमः। ॐ वन्द्यायै नमः। ॐ वन्दारुजनवत्सलायै नमः। ॐ वाग्वादिन्यै नमः। ॐ वामकेश्यै नमः। ॐ वह्निमण्डलवासिन्यै नमः। ॐ भक्तिमल्कल्पलतिकायै नमः। ॐ पशुपाशविमोचिन्यै नमः। ॐ संहृताशेषपाषण्डायै नमः। ॐ सदाचारप्रवर्तिकायै नमः। ॐ तापत्रयाग्निसन्दप्तसमाह्लादनचन्द्रिकायै नमः। ॐ तरुण्यै नमः। ॐ तापसाराध्यायै नमः। ॐ तनुमध्यायै नमः। ॐ तमोपहायै नमः। ॐ चित्यै नमः। ॐ तल्पदलक्ष्यार्थायै नमः। ॐ चिदेकरसरूपिण्यै नमः। ॐ स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्दत्यै नमः। ॐ परायै नमः। ॐ प्रत्यक्षितिरूपायै नमः। ॐ पश्यन्तै नमः। ॐ परदेवतायै नमः। ॐ मध्यमायै नमः। ॐ वैखरीरूपायै नमः। ॐ भक्तमानसहंसिकायै नमः। ॐ कामेश्वरप्राणनाड्यै नमः। ॐ कृतज्ञायै नमः। ॐ कामपूजितायै नमः। ॐ शृङ्गाररससम्पूर्णायै नमः। ॐ जयायै नमः। ॐ जालन्धरस्थितायै नमः। ॐ मोढ्याणपीठनिलयायै नमः। ॐ बिन्दुमण्डलवासिन्यै नमः। ॐ रहोयागक्रमाराध्यायै नमः। ॐ रहस्तर्पणतर्पणाय। तर्पितायै नम ॐ सद्यप्रसादिन्यै नम ॐ विश्वसाक्षिण्यै नम ॐ साक्षिवर्जितायै नम ॐ षडङ्गदेवतायुक्तायै नम ॐ षड्गुण्यपरिपूरितायै नम ॐ नित्यक्लिन्नायै नम ॐ निरुपमायै नम ॐ निर्वाणसुखदायिन्यै नम ॐ नित्यषोडशिकारूपायै नम ॐ श्रीगण्डार्धशरीरिण्यै नम ॐ प्रभावत्यै नम ॐ प्रभारूपायै नम ॐ प्रसिद्धायै नम ॐ परमेश्वर्यै नम ॐ मूलप्रकृत्यै नम ॐ अव्यक्तायै नम ॐ व्यक्ताव्यक्तस्वरूपिण्यै नम ॐ व्यापिन्यै नम ॐ विविधाकारायै नम ॐ विद्याविद्यास्वरूपिण्यै नम ॐ महाकामेशनयनकुमुदाह्लादकौमुद्यै नम ॐ भक्तहार्दतमोभेदभानुमद्भानुसन्दत्यै नम ॐ शिवदूत्यै नम ॐ शिवाराध्यायै नम ॐ शिवमूर्त्यै नम ॐ शिवङ्कर्यै नम ॐ शिवप्रियायै नम ॐ शिवपरायै नम ॐ शिष्टेष्टायै नम ॐ शिष्टपूजितायै नम ॐ अप्रमेयायै नम ॐ स्वप्रकाशायै नम ॐ मनोवाचामगोचरायै नम ॐ पिच्छक्त्यै नम ॐ चेतनारूपायै नम ॐ जडशक्त्यै नम ॐ जडात्मिकायै नम ॐ गायत्र्यै नम ॐ व्याहृत्यै नम ॐ सन्ध्यायै नम ॐ द्विजवृन्दनिषेवितायै नम ॐ तत्त्वासनायै नम ॐ तस्मै नम ॐ तुभ्यं नम ॐ मय्यै नम ॐ पञ्चकोशान्तरस्थितायै नम ॐ निस्सीममहिम्ने नम ॐ नित्ययौवनायै नम ॐ मदशालिन्यै नम ॐ मदघूर्णितरक्ताक्ष्यै नम ॐ मदपाडलगण्डभुवे नम ॐ चन्दनद्रवदिग्धाङ्ग्यै नम ॐ चाम्पेयकुसुमप्रियायै नम ॐ कुशलायै नम ॐ कोमलाकारायै नम ॐ कुरुकुल्लायै नम ॐ कुलेश्वर्यै नम ॐ कुलकुण्डालयायै नम ॐ कौलमार्गतल्परसेवितायै नम ॐ कुमारगणनाथाम्बायै नम ॐ तुष्ट्यै नम ॐ पुष्ट्यै नम ॐ मत्यै नम ॐ धृत्यै नम ॐ शान्त्यै नम ॐ स्वस्तिमत्यै नम ॐ कान्त्यै नम ॐ नन्दिन्यै नम ॐ विघ्ननाशिन्यै नम ॐ तेजोवत्यै नम ॐ त्रिनयनायै नम ॐ लोलाक्षी कामरूपिण्यै नम ॐ मालिन्यै नम ॐ हंसिन्यै नम ॐ मात्रे नम ॐ मलयाजलवासिन्यै नम ॐ सुमुख्यै नम ॐ नलिन्यै नम ॐ सुभ्रुवे नम ॐ शोभनायै नम ॐ सुरनायिकायै नम ॐ कालकण्ठ्यै नम ॐ कान्तिमत्यै नम ॐ क्षोभिण्यै नम ॐ सूक्ष्मरूपिण्यै नम ॐ वज्रेश्वर्यै नम ॐ वामदेव्यै नम ॐ वयोवस्थाविवर्जितायै नम ॐ सिद्धेश्वर्यै नम ॐ सिद्धविद्यायै नम ॐ सिद्धमात्रे नम ॐ यशस्विन्यै नम ॐ विशुद्धिचक्रनिलयायै नम ॐ आरक्तवर्णायै नम ॐ त्रिलोचनायै नम ॐ खट्वाङ्गादिप्रहरणायै नम ॐ वदनैकसमन्वितायै नम ॐ पायसान्नप्रियायै नम ॐ त्वक्स्थायै नम ॐ पशुलोकभयङ्कर्यै नम ॐ अमृतादिमहाशक्तिसंवृतायै नम ॐ डागिनीश्वर्यै नम ॐ अनाहदाब्जनिलयायै नम ॐ श्यामाभायै नम ॐ वदनद्वयायै नम ॐ दंष्ट्रोज्ज्वलायै नम ॐ अक्षमालादिधरायै नम ॐ रुधिरसंस्थितायै नम। ॐ काळरात्र्यादिशक्त्यौघवृतायै नमः। ॐ स्निग्धौदनप्रियायै नमः। ॐ महावीरेन्द्रवरदायै नमः। ॐ राकिण्यम्बास्वरूपिण्यै नमः। ॐ मणिपूराब्जनिलयायै नमः। ॐ वदनत्रयसंयुतायै नमः। ॐ वज्रादिकायुधोपेतायै नमः। ॐ डामर्यादिभिरावृतायै नमः। ॐ रक्तवर्णायै नमः। ॐ मांसनिष्ठायै नमः। ॐ गुडान्नप्रीतमानसायै नमः। ॐ समस्तभक्तसुखदायै नमः। ॐ लाकिन्यम्बास्वरूपिण्यै नमः। ॐ स्वाधिष्ठानाम्बुजगतायै नमः। ॐ चतुर्वक्त्रमनोहरायै नमः। ॐ शूलाद्यायुधसम्पन्नायै नमः। ॐ पीतवर्णायै नमः। ॐ अतिगर्वितायै नमः। ॐ मेदोनिष्ठायै नमः। ॐ मधुप्रीतायै नमः। ॐ बन्दिन्यादिसमन्वितायै नमः। ॐ दध्यन्नासक्तहृदयायै नमः। ॐ काकिनीरूपधारिण्यै नमः। ॐ मूलाधाराम्बुजारूढायै नमः। ॐ पञ्चवक्त्रायै नमः। ॐ अस्थिसंस्थितायै नमः। ॐ अङ्कुशादिप्रहरणायै नमः। ॐ वरदादिनिषेवितायै नमः। ॐ मुल्गौदनासक्तचित्तायै नमः। ॐ साकिन्यम्बास्वरूपिण्यै नमः। ॐ आज्ञाचक्राब्जनिलयायै नमः। ॐ शुक्लवर्णायै नमः। ॐ षडाननायै नमः। ॐ मज्जासंस्थायै नमः। ॐ हंसवती मुख्यशक्तिसमन्वितायै नमः। ॐ हरिद्रान्नैकरसिकायै नमः। ॐ हाकिनीरूपधारिण्यै नमः। ॐ सहस्रदलपद्मस्थायै नमः। ॐ सर्ववर्णोपशोभितायै नमः। ॐ सर्वायुधधरायै नमः। ॐ शुक्लसंस्थितायै नमः। ॐ सर्वतोमुख्यै नमः। ॐ सर्वौदनप्रीतचित्तायै नमः। ॐ याकिन्यम्बास्वरूपिण्यै नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ ममत्यै नमः। ॐ मेधायै नमः। ॐ श्रुत्यै नमः। ॐ स्मृत्यै नमः। ॐ अनुत्तमायै नमः। ॐ पुण्यकीर्त्यै नमः। ॐ पुण्यलभ्यायै नमः। ॐ पुण्यश्रवणकीर्तनायै नमः। ॐ पुलोमजार्चितायै नमः। ॐ बन्धमोचिन्यै नमः। ॐ बर्बराळकायै नमः। ॐ विमर्शरूपिण्यै नमः। ॐ विद्यायै नमः। ॐ वियदादिजगल्प्रसुवे नमः। ॐ सर्वव्याधिप्रशमन्यै नमः। ॐ सर्वमृत्युनिवारिण्यै नमः। ॐ अग्रगण्यायै नमः। ॐ अचिन्त्यरूपायै नमः। ॐ कलिकन्मषनाशिन्यै नमः। ॐ कात्यायन्यै नमः। ॐ कालहन्त्रै नमः। ॐ कमलाक्षनिषेवितायै नमः। ॐ ताम्बूलपूरितमुख्यै नमः। ॐ दाडिमीकुसुमप्रभायै नमः। ॐ मृगाक्ष्यै नमः। ॐ मोहिन्यै नमः। ॐ मुख्यायै नमः। ॐ मृडान्यै नमः। ॐ मित्ररूपिण्यै नमः। ॐ नित्यतृप्तायै नमः। ॐ भक्तनिधये नमः। ॐ नियन्त्र्यै नमः। ॐ निखिलेश्वर्यै नमः। ॐ मैत्र्यादिवासनालभ्यायै नमः। ॐ महाप्रलयसाक्षिण्यै नमः। ॐ पराशक्त्यै नमः। ॐ परानिष्ठायै नमः। ॐ प्रज्ञानघनरूपिण्यै नमः। ॐ माध्वीपानालसायै नमः। ॐ मत्तायै नमः। ॐ मातृकावर्णरूपिण्यै नमः। ॐ महाकैलासनिलयायै नमः। ॐ मृणालमृदुदोर्लतायै नमः। ॐ महनीयायै नमः। ॐ दयामूर्त्यै नमः। ॐ महासाम्राज्यशालिन्यै नमः। ॐ आत्मविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ श्रीविद्यायै नमः। ॐ कामसेवितायै नमः। ॐ श्रीषोडशाक्षरी विद्यायै नमः। ॐ ॐ त्रिकूडायै नमः। ॐ कामकोडिकायै नमः। ॐ कडाक्षकिङ्करीभूतकमलाकोडिसेवितायै नमः। ॐ शिरस्थितायै नमः। ॐ चन्द्रनिभायै नमः। ॐ फालस्थायै नमः। ॐ इन्द्रधनुप्रभायै नमः। ॐ हृदयस्थायै नमः। ॐ रविप्रख्यायै नमः। ॐ त्रिकोणान्तरदीपिकायै नमः। ॐ दाक्षायण्यै नमः। ॐ दैत्यहन्त्र्यै नमः। ॐ दक्षयज्ञविनाशिन्यै नमः। ॐ दरान्दोलितदीर्घाक्ष्यै नमः। ॐ दरहासोज्ज्वलन्मुख्यै नमः। ॐ गुरुमूर्त्यै नमः। ॐ गुणनिधये नमः। ॐ गोमात्रे नमः। ॐ गुहजन्मभुवे नमः। ॐ देवेश्यै नमः। ॐ दण्डनीतिस्थायै नमः। ॐ दहराकाशरूपिण्यै नमः। ॐ प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजितायै नमः। ॐ कलात्मिकायै नमः। ॐ कलानाथायै नमः। ॐ काव्यालापविनोदिन्यै नमः। ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः। ॐ आदिशक्त्यै नमः। ॐ अमेयायै नमः। ॐ आत्मने नमः। ॐ परमायै नमः। ॐ पावनाकृतये नमः। ॐ अनेककोटिब्रह्माण्डजनन्यै नमः। ॐ दिव्यविग्रहायै नमः। ॐ क्लीङ्कार्यै नमः। ॐ केवलायै नमः। ॐ गुह्यायै नमः। ॐ कैवल्यपददायिन्यै नमः। ॐ त्रिपुरायै नमः। ॐ त्रिजगद्वन्द्यायै नमः। ॐ त्रिमूर्त्यै नमः। ॐ त्रिदशेश्वर्यै नमः। ॐ त्र्यक्षर्यै नमः। ॐ दिव्यगन्धाढ्यायै नमः। ॐ सिन्दूरतिलकाञ्चितायै नमः। ॐ उमायै नमः। ॐ शैलेन्द्रतनयायै नमः। ॐ गौर्यै नमः। ॐ गन्धर्वसेवितायै नमः। ॐ विश्वगर्भायै नमः। ॐ स्वर्णगर्भायै नमः। ॐ अवरदायै नमः। ॐ वागधीश्वर्यै नमः। ॐ ध्यानगम्यायै नमः। ॐ अपरिच्छेद्यायै नमः। ॐ ज्ञानदायै नमः। ॐ ज्ञानविग्रहायै नमः। ॐ सर्ववेदान्तसंवेद्यायै नमः। ॐ सत्यानन्दस्वरूपिण्यै नमः। ॐ लोपामुद्रार्चितायै नमः। ॐ लीलाक्लुप्तब्रह्माण्डमण्डलायै नमः। ॐ अदृश्यायै नमः। ॐ दृश्यरहितायै नमः। ॐ विज्ञात्रै नमः। ॐ वेद्यवर्जितायै नमः। ॐ योगिन्यै नमः। ॐ योगदायै नमः। ॐ योग्यायै नमः। ॐ योगानन्दायै नमः। ॐ युगन्धरायै नमः। ॐ इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिण्यै नमः। ॐ सर्वाधारायै नमः। ॐ सुप्रतिष्ठायै नमः। ॐ सदसद्रूपधारिण्यै नमः। ॐ अष्टमूर्त्यै नमः। ॐ अजाजैत्र्यै नमः। ॐ लोकयात्राविधायिन्यै नमः। ॐ एकाकिन्यै नमः। ॐ भूमरूपायै नमः। ॐ निर्द्वैतायै नमः। ॐ द्वैतवर्जितायै नमः। ॐ अन्नदायै नमः। ॐ वसुदायै नमः। ॐ वृद्धायै नमः। ॐ ब्रह्मात्मैक्यस्वरूपिण्यै नमः। ॐ बृहत्यै नमः। ॐ ब्राह्मण्यै नमः। ॐ ब्राह्म्यै नमः। ॐ ब्रह्मानन्दायै नमः। ॐ बलिप्रियायै नमः। ॐ भाषारूपायै नमः। ॐ बृहत्सेनायै नमः। ॐ भावाभावविवर्जितायै नमः। ॐ सुखाराध्यायै नम ॐ शुभकर्यै नम ॐ शोभनासुलभागत्यै नम ॐ राजराजेश्वर्यै नम ॐ राज्यदायिन्यै नम ॐ राज्यवल्लभायै नम ॐ राजल्कृपायै नम ॐ राजपीठनिवेशितनिजाश्रितायै नम ॐ राज्यलक्ष्म्यै नम ॐ कोशनाथायै नम। ॐ चतुरङ्गबलेश्वर्यै नम ॐ साम्राज्यदायिन्यै नम ॐ सत्यसन्धायै नम ॐ सागरमेखलायै नम ॐ दीक्षितायै नम ॐ दैत्यशमन्यै नम ॐ सर्वलोकवशङ्कर्यै नम ॐ सर्वार्थदात्र्यै नम ॐ सावित्र्यै नम ॐ सच्चिदानन्दरूपिण्यै नम ॐ देशकालापरिच्छिन्नायै नम ॐ सर्वगायै नम ॐ सर्वमोहिन्यै नम ॐ सरस्वत्यै नम ॐ शास्त्रमय्यै नम ॐ गुहाम्बायै नम ॐ गुह्यरूपिण्यै नम ॐ सर्वोपाधिविनिर्मुक्तायै नम ॐ सदाशिवपतिव्रतायै नम ॐ सम्प्रदायेश्वर्यै नम। ॐ साधुने नम ॐ यै नम ॐ गुरुमण्डलरूपिण्यै नम ॐ कुलोत्तीर्णायै नम ॐ भगाराध्यायै नम ॐ मायायै नम ॐ मधुमत्यै नम ॐ मह्यै नम ॐ गणाम्बायै नम ॐ गुह्याकाराध्यायै नम ॐ कोमलाङ्ग्यै नम ॐ गुरुप्रियायै नम ॐ स्वतन्त्रायै नम ॐ सर्वतन्त्रेश्यै नम ॐ दक्षिणामूर्तिरूपिण्यै नम ॐ सनकादिसमाराध्यायै नम ॐ शिवज्ञानप्रदायिन्यै नम ॐ चिल्कलायै नम ॐ आनन्दकलिकायै नम ॐ प्रेमरूपायै नम ॐ प्रियङ्कर्यै नम ॐ नामपारायणप्रीतायै नम ॐ नन्दिविद्यायै नम ॐ नडेश्वर्यै नम ॐ मिथ्याजगदधिष्ठानायै नम ॐ मुक्तिदायै नम ॐ मुक्तिरूपिण्यै नम ॐ लास्यप्रियायै नम ॐ लयकर्यै नम ॐ लज्जायै नम ॐ रम्भादिवन्दितायै नम ॐ भवदावसुधावृष्ट्यै नम ॐ पापारण्यदवानलायै नम ॐ दौर्भाग्यतूलवातूलायै नम ॐ जराध्वान्तरविप्रभायै नम ॐ भाग्याब्धिचन्द्रिकायै नम ॐ भक्तचित्तकेकिघनाघनायै नम ॐ रोगपर्वतदम्भोळये नम ॐ मृत्युदारुकुठारिकायै नम ॐ महेश्वर्यै नम ॐ महाकाल्यै नम ॐ महाग्रासायै नम ॐ महाशनायै नम ॐ अपर्णायै नम ॐ चण्डिकायै नम ॐ चण्डमुण्डासुरनिषूदिन्यै नम ॐ क्षराक्षरात्मिकायै नम ॐ सर्वलोकेश्यै नम ॐ विश्वधारिण्यै नम ॐ त्रिवर्गदात्र्यै नम ॐ सुभगायै नम ॐ त्र्यम्बकायै नम ॐ त्रिगुणात्मिकायै नम ॐ स्वर्गापवर्गदायै नम ॐ शुद्धायै नम ॐ जपापुष्पनिभाकृत्यै नम ॐ ओजोवत्यै नम ॐ द्युतिधरायै नम ॐ यज्ञरूपायै नम ॐ प्रियव्रतायै नम ॐ दुराराध्यायै नम ॐ दुराधर्षायै नम ॐ पाटलीकुसुमप्रियायै नम ॐ महत्यै नम ॐ मेरुनिलयायै नम ॐ मन्दारकुसुमप्रियायै नम ॐ वीराराध्यायै नम ॐ विराड्रूपायै नम ॐ विरजसे नम ॐ विश्वतोमुख्यै नम। ॐ प्रत्यग्रूपायै नमः। ॐ पराकाशायै नमः। ॐ प्राणदायै नमः। ॐ प्राणरूपिण्यै नमः। ॐ मार्ताण्डभैरवाराध्यायै नमः। ॐ मन्त्रिणीन्यस्तराज्यधुरे नमः। ॐ त्रिपुरेश्यै नमः। ॐ जयत्सेनायै नमः। ॐ निस्त्रैगुण्यायै नमः। ॐ परापरायै नमः। ॐ सत्यज्ञानानन्दरूपायै नमः। ॐ सामरस्य परायणायै नमः। ॐ कपर्दिन्यै नमः। ॐ कलामालायै नमः। ॐ कामदुहे नमः। ॐ कामरूपिण्यै नमः। ॐ कलानिधये नमः। ॐ काव्यकलायै नमः। ॐ रसज्ञायै नमः। ॐ रसशेवधये नमः। ॐ पुष्टायै नमः। ॐ पुरातनायै नमः। ॐ पूज्यायै नमः। ॐ पुष्करायै नमः। ॐ पुष्करेक्षणायै नमः। ॐ परस्मै ज्योतिषे नमः। ॐ परस्मै धाम्ने नमः। ॐ परमाणवे नमः। ॐ पराल्परायै नमः। ॐ पाशहस्तायै नमः। ॐ पाशहन्त्र्यै नमः। ॐ परमन्त्रविभेदिन्यै नमः। ॐ मूर्तायै नमः। ॐ अमूर्तायै नमः। ॐ अनित्यतृप्तायै नमः। ॐ मुनिमानसहंसिकायै नमः। ॐ सत्यव्रतायै नमः। ॐ सत्यरूपायै नमः। ॐ सर्वान्तरामिण्यै नमः। ॐ सत्यै नमः। ॐ ब्रह्माण्यै नमः। ॐ ब्रह्मणे नमः। ॐ जनन्यै नमः। ॐ बहुरूपायै नमः। ॐ बुधार्चितायै नमः। ॐ प्रसवित्र्यै नमः। ॐ प्रचण्डायै नमः। ॐ आज्ञायै नमः। ॐ प्रतिष्ठायै नमः। ॐ प्रकटाकृत्यै नमः। ॐ प्राणेश्वर्यै नमः। ॐ प्राणदात्र्यै नमः। ॐ पञ्चाशल्पीठरूपिण्यै नमः। ॐ विशृङ्खलायै नमः। ॐ विविक्तस्थायै नमः। ॐ वीरमात्रे नमः। ॐ वियल्प्रसुवे नमः। ॐ मुकुन्दायै नमः। ॐ मुक्तिनिलयायै नमः। ॐ मूलविग्रहरूपिण्यै नमः। ॐ भावज्ञायै नमः। ॐ भवरोगघ्न्यै नमः। ॐ भवचक्रप्रवर्तिन्यै नमः। ॐ छन्दस्सारायै नमः। ॐ शास्त्रसारायै नमः। ॐ मन्त्रसारायै नमः। ॐ तलोदर्यै नमः। ॐ उदारकीर्तये नमः। ॐ उद्दामवैभवायै नमः। ॐ वर्णरूपिण्यै नमः। ॐ जन्ममृत्युजरातप्तजनविश्रान्तिदायिन्यै नमः। ॐ सर्वोपनिषदुल्खुष्टायै नमः। ॐ शान्त्यतीतकलात्मिकायै नमः। ॐ गम्भीरायै नमः। ॐ गगनान्दस्थायै नमः। ॐ गर्वितायै नमः। ॐ गानलोलुपायै नमः। ॐ कल्पनारहितायै नमः। ॐ काष्ठायै नमः। ॐ अकान्दायै नमः। ॐ कान्दार्थविग्रहायै नमः। ॐ कार्यकारणनिर्मुक्तायै नमः। ॐ कामकेलितरङ्गितायै नमः। ॐ कनल्कनकताडङ्गायै नमः। ॐ लीलाविग्रहधारिण्यै नमः। ॐ अजायै नमः। ॐ क्षयविनिर्मुक्तायै नमः। ॐ मुक्तायै नमः। ॐ क्षिप्रप्रसादिन्यै नमः। ॐ अन्तर्मुखसमाराध्यायै नमः। ॐ बहिर्मुखसुदुर्लभायै नमः। ॐ त्रय्यै नमः। ॐ त्रिवर्गनिलयायै नमः। ॐ त्रिस्थायै नमः। ॐ त्रिपुरमालिन्यै नमः। ॐ निरामयायै नमः। ॐ निरालम्बायै नमः। ॐ स्वात्मारामायै नम ॐ सुधासृत्यै नम ॐ संसारपङ्गनिर्मग्नसमुद्धरणपण्डितायै नमः। ॐ यज्ञप्रियायै नम ॐ यज्ञकर्त्रै नम ॐ यजमानस्वरूपिण्यै नम ॐ धर्माधारायै नम ॐ धनाध्यक्षायै नम ॐ धनधान्यविवर्धिन्यै नम ॐ विप्रप्रियायै नम ॐ विप्ररूपायै नम ॐ विश्वभ्रमणकारिण्यै नम ॐ विश्वग्रासायै नमः। ॐ विद्रुमाभायै नम ॐ वैष्णव्ये नम ॐ विष्णुरूपिण्यै नम ॐ अयोनये नम ॐ योनिनिलयायै नम ॐ कूटस्थायै नम ॐ कुलरूपिण्यै नम ॐ वीरगोष्ठिप्रियायै नम ॐ वीरायै नम ॐ नैष्कर्म्यायै नमः। ॐ नादरूपिण्यै नम ॐ विज्ञानकलनायै नम ॐ कल्यायै नम ॐ विदग्धायै नम ॐ बैन्दवासनायै नम ॐ तत्त्वाधिकायै नम ॐ तत्त्वमय्यै नम ॐ तत्त्वमर्थस्वरूपिण्यै नम ॐ सामगानप्रियायै नम ॐ सौम्यायै नमः। ॐ सदाशिवकुटुम्बिन्यै नम ॐ सव्यापसव्यमार्गस्थायै नम ॐ सर्वापद्यनिवारिण्यै नम ॐ स्वस्थायै नम ॐ स्वभावमधुरायै नम ॐ धीरायै नम ॐ धीरसमर्चितायै नम ॐ चैतन्यार्घ्यसमाराध्यायै नम ॐ चैतन्यकुसुमप्रियायै नम ॐ सदोदितायै नमः। ॐ सदातुष्टायै नम ॐ तरुणादित्यपाडलायै नम ॐ दक्षिणादक्षिणाराध्यायै नम ॐ दरस्मेरमुखाम्बुजायै नम ॐ कौलिनी केवलायै नम ॐ अनर्घ्यकैवल्यपददायिन्यै नम ॐ स्तोत्रप्रियायै नम ॐ स्तुतिमत्यै नम ॐ श्रुतिसंस्तुतवैभवायै नम ॐ मनस्विन्यै नमः। ॐ मानवत्यै नम ॐ महेश्यै नम ॐ मङ्गलाकृत्यै नम ॐ विश्वमात्रे नम ॐ जगद्धात्र्यै नम ॐ विशालाक्ष्यै नम ॐ विरागिण्यै नम ॐ प्रगद्भायै नम ॐ परमोदारायै नम ॐ परामोदायै नम। ॐ मनोमय्यै नम ॐ व्योमकेश्यै नम ॐ विमानस्थायै नम ॐ वज्रिण्यै नम ॐ वामकेश्वर्यै नम ॐ पञ्चयज्ञप्रियायै नम ॐ पञ्चप्रेतमञ्जाधिशायिन्यै नम ॐ पञ्चम्यै नम ॐ पञ्चभूतेश्यै नम ॐ पञ्चसङ्ख्योपचारिण्यै नम ॐ शाश्वत्यै नम ॐ शाश्वतैश्वर्यायै नम ॐ शर्मदायै नम ॐ शम्भुमोहिन्यै नम ॐ धरायै नम ॐ धरसुतायै नम ॐ धन्यायै नम ॐ धर्मिण्यै नम ॐ धर्मवर्धिन्यै नम ॐ लोकातीतायै नम ॐ गुणातीतायै नम ॐ सर्वातीतायै नम ॐ शमात्मिकायै नम ॐ बन्धूककुसुमप्रख्यायै नम ॐ बालायै नम ॐ लीलाविनोदिन्यै नम ॐ सुमङ्गल्यै नम ॐ सुखकर्यै नम ॐ सुवेषाढ्यायै नम ॐ सुवासिन्यै नम ॐ सुवासिन्यर्चनप्रीतायै नम ॐ आशोभनायै नम ॐ शुद्धमानसायै नम ॐ बिन्दुदर्पणसन्तुष्टायै नम ॐ पूर्वजायै नम ॐ त्रिपुराम्बिकायै नम ॐ दशमुद्रासमाराध्यायै नम ॐ त्रिपुरा श्रीवशङ्कर्यै नम ॐ ज्ञानमुद्रायै नम ॐ ज्ञानगम्यायै नम ॐ ज्ञानज्ञेयस्वरूपिण्यै नम ॐ योनिमुद्रायै नमः। ॐ त्रिखण्डेश्यै नमः। ॐ त्रिगुणायै नमः। ॐ अम्बायै नमः। ॐ त्रिकोणगायै नमः। ॐ अनघायै नमः। ॐ अद्भुतचारित्र्यायै नमः। ॐ वाञ्छितार्थप्रदायिन्यै नमः। ॐ अभ्यासातिशयज्ञातायै नमः। ॐ षडध्वातीतरूपिण्यै नमः। ॐ अव्याजकरुणामूर्तये नमः। ॐ अज्ञानध्वान्तदीपिकायै नमः। ॐ आबालगोपविदितायै नमः। ॐ सर्वानुल्लङ्घ्यशासनायै नमः। ॐ श्रीचक्रराजनिलयायै नमः। ॐ श्रीमल्त्रिपुरसुन्दर्यै नमः। ॐ श्रीशिवायै नमः। ॐ शिवशक्त्यैक्यरूपिण्यै नमः। ॐ ललिताम्बिकायै नमः।